सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये सर्वलौकिककर्मभ्यो विमुक्तानां हितायनै मुक्तिमुक्तिप्रदं जप्यमनुब्रूहि दयानिधे सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये ऋणांशि प्रधर्मार्थसाधनम् आद्यन्ति मानवाः सर्वे धनाभावेन केवलम् सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी सर्वेषां सारभूतैका विद्यानां केन कीर्तिता प्रत्यक्षसिद्धिदा ब्रह्मन्तामच्चक्ष्वदयानिधे सनत्कुमार उवाच साधुपृष्टं महाभागा सर्वलोकहितैषिणी महातावेश धर्मश्च नान्येषामिति मे मतिः ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मभिः स्रम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम् यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनस्तज्जपाज्ञापि सर्वेष्टार्थानवाप्नुयात् अस्य श्रीलक्ष्मी दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकरमचिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः अनुष्ठुप् छन्दः विष्णुमाया शक्ति महालक्ष्मी ही परा देवता श्री महालक्ष्मी प्रसाद द्वारा सर्वेष्टार्थ सिद्ध्यर्थे जपे विनियोगः क्रौमित्यादि षडङ्गन्यासः ध्यानम् पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम् पूर्णेन्दुबिम्बवदनां रत्नाभरणभूषितां वरदाभयहस्ताभ्यां ध्यायेच्च